अलसस्य कुतो विद्या अविद्यस्य कुतो धनम् अधनस्य कुतो मित्रम् अमित्रस्य कुतः सुखम् न चोरहार्यम् न च राजहार्यम् न भ्रातृभाज्यम् न च भार्कारी व्यय कृते वर्धत एव नित्यम् विद्या धनं सर्वधन प्रधानम् शैलशैलेन माणिक्यम् मौक्तिकं न गजे गजे साधवानैहि सर्वत्र चन्दनं न वने वने उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथै नैहि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगा नमन्ति फलिनो वृक्षा नमन्ति गुणिनो जना शुष्कवृक्षाश्च मूर्खाश्च न नमन्ति कदाचन।